चतुर्विंशतिदशकं दशकं 24 प्रह्लादचरितम्। हिरण्याक्षे पुत्री प्रवरवपुषा देवभवता हते शोकक्रोधक्लपितधृतिः एतस्य सहजः। हिरण्यप्रारम्भः कशिपुः अमरारातिसदसि प्रतिज्ञामातेने तवखिल वधार्थं मधुरिपो। विधातारं घोरं सखलु तपसि त्वान चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तः जगदिह भवन्नायकमिदं परेक्षुन्धन्निन्द्रात् अहरत दिवं त्वाम् अगणयन्। निहन्तुं त्वां भूयः तव पदम् अवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्धितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्रापि अखिल भुवनान्ते च मृगयन् भियायातं मत्वा स खलु जितकाशी निववृते। ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनिर्वीणापाणः अधिगतभवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समीत्य त्वयि गतस्त्वद्भक्तानां वरद परमोदाहरणताम्। सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिः अशिक्ष्य चिरममुं गुरुप्रोक्तं चासौ इदमिदम् अभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे। अधीतेषु श्रेष्ठं किमिति परिपृष्ठेत तनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजम् अतिरस्येति अभिवदन् वधोपायानस्मिन् व्यतनुत